रसः अस्मद्वृद्धप्रपितामह सहृदयगोष्ठी गरिष्ठ कविपंडित मुख्य श्रीमन्नारायण पादैः उक्तम् रसस्य प्राणः भवति विस्मयः इति नारायणपादैरुक्तं तत् नारायणपादेन उक्तं साक्षात् एतद् ग्रन्थकृता न प्राप्तं स्यात् तस्मात् कथयति तदुक्तं धर्मदत्तेन स्वग्रन्थे रसे सारश्चमत्कारः सर्वत्राप्यनुभूयते तच्चमत्कारसारत्वे सर्वत्राप्यद्भुतो रसः तस्मादद्भुतमेवाह कृति नारायणो रसम्। रसे सारः नाम चमत्कारः सः सर्वत्र अनुभूयते सर्वस्मिन् रसे अपि अनुभूयते इत्यर्थः। यदि तदा एवं चमत्कारसार एव रसः चमत्कार एव अस्य सारभागः इति यदा स्वीक्रियते तदा सर्वत्राप्यद्भुतो रसः सर्वस्मिन् रसे स्यूततया अनुगततया तिष्ठति अद्भुतरसः तस्मात् अद्भुतमेवाह कृति नारायणो रसम्। तस्मात् अयं पंडितः नारायणः अद्भुतम् एव रसम् आह अद्भुत एव वस्तुतः रसः इति उक्तम्। ईदृशाः सिद्धान्ताः अस्माभिः न स्वीक्रियन्ते। अद्भुत एव रसः एवं बहवः उक्तवन्तः स्वाभिप्रायम् उक्त्वा मौढ्यं प्रकटितवन्तः। यदि ज्ञानं नास्ति तूष्णीं तिष्ठति। शृंगार एव रसः इति उक्तवान् भोजराजः। अन्ये रसाः सन्ति चेदपि शृंगारस्य एव विकृतयः। भवभूतिः उक्तवान् एको रसः करुण एव एक एव रसः करुणरसः अन्ये अस्य विकृतयः। भवतः गृहे शिष्याणां पत्न्याः पुरस्तात् प्रतिपादयतु पंडितानां गोष्ठीमागत्य इत्थं दुष्टं वाक्यमुच्चार्य दुर्गन्धयुक्तं वायुमत्र मा प्रसारयतु अद्भुतमेवाह कृति नारायणो रसम्। एतादृशं नाङ्गीक्रियते। आनन्दः सर्वानुगतः धर्मः इति तु अङ्गीक्रियते। सर्वस्मिन् रसे आनन्दः सर्वानुगतः धर्मः सर्वत्र अस्ति इति वक्तव्यम्। सर्वत्र आश्चर्यमस्ति करुणानुभवे कुत्र आश्चर्यम् अनुभूयते? नारायणस्य अनुभूयते। वृद्धप्रपितामहस्य अस्माकं न भवति। यत् कस्यचिदप्यालङ्कारिकस्य एवं न भवति। कैश्चित् आस्वाद्यते इत्युक्तवान्। लोकोत्तरचमत्कार प्राणः कैश्चित् प्रमातृभिः आस्वाद्यते। कैश्चित् नाम कः अर्थः? प्राक्तनपुण्यशालिभिः आस्वाद्यते ईदृशः रसः। सत्वोद्रेकात् अखण्डस्वप्रकाशानन्दचिन्मयः इत्यादि श्लोकेन सः यादृशं प्रतिपादितवान् रसं तादृशः रसः प्राक्तनपुण्यशालिभिः लभ्यते। अर्थात् अत्यन्तपरिशुद्ध सहृदयत्वम् आवश्यकं भवति। तदर्थं परिपक्वसंस्कारः आवश्यकः भवति।
तस्मात् प्राक्तनपुण्यशालिभिः जरन्नैयायिकाद्याः तद् रसानुभवं प्राप्तुं नार्हन्ति। रसानुभवः एव न भवति। काव्यं शृणोति किन्तु अनुभवः एव न भवति। यतोहि सहृदयत्वं नास्ति। सहृदयत्वे प्राप्तव्ये पुण्यसंस्कारसङ्ग्रहः आवश्यकः, हृदयशुद्धिः आवश्यकी, अन्यथा न भवति। तस्मात् कैश्चित् प्रमातृभिः कैश्चिदेव सहृदयैः एतत् अनुभूयते। तदुक्तं पुण्यवन्तः प्रमिन्वन्ति योगिवद्रससन्ततिं। तस्य वाक्यं न ज्ञायते। पुण्यवन्तः प्रमिन्वन्ति योगिवद्रससन्ततिं। पुण्यवन्तः योगिवत् रससन्ततिं प्रमिन्वन्ति आस्वादयन्ति। मिनोति प्रमिणोति प्रमिन्वन्ति। मिनोति मिनुतः मिन्वन्ति प्रमिन्वन्ति। अनुमिनोति इत्यादि प्रयोगः क्रियते। अनु इत्युपसर्गः, अत्र प्र इत्युपसर्गः। रसानुभवं प्राप्नुवन्ति पुण्यवन्तः। कथं? योगिवत्। रससन्ततिः नाम रसधारा इत्यर्थः अथवा रससमूहः इत्यर्थः। सन्ततिः। तस्मात् पुण्यवतामेव रसप्राप्तिः भवति, सर्वेषां न भवति। यद्यपि स्वादः काव्यार्थसंवेदात् आत्मानन्दसमुद्भवः इत्युक्तदिशा रसस्य आस्वादनातिरिक्तत्वं, रसस्य आस्वाद अनतिरिक्तत्वं, तथापि रसः स्वाद्यते इति काल्पनिकं भेदमुररीकृत्य कर्मकर्तरि वा प्रयोगः। वस्तुस्थितिः इत्थमस्ति। यद्यपि स्वादः काव्यार्थसंवेदात् आत्मानन्दसमुद्भवः इति केनचित् प्राक्तनेन उक्तमस्ति। स्वादः नाम रसास्वादः। अयं काव्यार्थसंवेदात्। काव्यार्थः विभाव अनुभाव संचारी भाव मिश्रितः अर्थः काव्यार्थः, कविवर्णित पदार्थः। तस्य संभेदात्। संभेदः नाम संयोगः, संपर्कः, अनुसन्धानं, तस्य ध्यानं मनसा। तेन आत्मानन्दसमुद्भवः भवति। आत्मानन्द एव तस्य मूलम्। उद्भवः नाम प्रभवः, उत्पत्तिकारणम्। आत्मानन्दः एव अस्य उत्पत्तेः मूलः। यथा अग्नितः स्फुलिङ्गः उत्पन्नः चेत्, स्फुलिङ्गः इति ज्ञायते वा? स्फुलिङ्गः। अग्नितः एकः स्फुलिङ्गः बहिः निस्सरति चेत् अग्नेः धर्माः ये सन्ति दाहकत्वादयः, ते धर्माः स्फुलिङ्गस्यापि अवश्यं वर्तन्ते। स्फुलिङ्गः अग्निसमुद्भवः। एवं रसः आत्मानन्दसमुद्भवः। तर्हि आनन्दरूपी एव इत्युक्तदिशा रसस्य आस्वाद अनतिरिक्तत्वं सिद्धमेव अस्ति। आस्वादभिन्नत्वं रसस्य नास्ति वस्तुतः। रसः नाम आस्वादः। आस्वादः स्वाद्यते इति न भवति। काव्यम् आस्वाद्यते, आस्वादः आस्वाद्यते इति न भवति। माधुर्यं खादति इति न भवति, मधुरं खादति इति तु युक्तम्। माधुर्यं खादति इति प्रयोगः अस्ति वा? माधुर्यं खादति इति प्रयोगः न भवति।
काव्ये तत्र अर्थः आस्वाद्यते, स्वादः न। यदा आस्वादावस्था भवति तदा आस्वादः, आस्वाद्यम्, आस्वादकः इति भेदत्रयम् अनुतिष्ठति। तथापि किं क्रियते? रसः स्वाद्यते कैश्चित् परमातृभिः, अयमास्वाद्यते रसः, कारिकायाम् उक्तः अयम् आस्वाद्यते। ततः आस्वाद्यते इति काल्पनिकं भेदम् उररीकृत्य प्रयोगः, काल्पनिकभेदः। पूर्वस्मिन् दिने मया उक्तं योगशास्त्रे अङ्गीक्रियते विकल्पप्रयोगः। तथा राहोः शिरः, राहोः शिरः पृथगस्ति, देहः पृथगस्ति, देहे शिरः अस्ति इति काल्पनिकं भेदं स्वीकृत्य राहोः शिरः इति प्रयोगः। तथा एव अत्र काल्पनिकं भेदम् उररीकृत्य, नाम अङ्गीकृत्य, उररीकृत्य अङ्गीकृत्य कर्मकर्तरि वा प्रयोगः अथवा कर्मकर्तरि प्रयोगः। कर्मकर्तरि प्रयोगः इति ज्ञायते वा? कर्मकर्तरि प्रयोगः कथं? भवद्भिः कर्तरि प्रयोगः ज्ञायते, कर्तरि प्रयोगः ज्ञायते, भावे प्रयोगः ज्ञायते, अयं कर्मकर्तरि प्रयोगः। कातन्त्रव्याकरणे अस्ति वा? कातन्त्रव्याकरणे नास्ति, ऐन्द्रव्याकरणे, पाणिनीयव्याकरणे अस्ति कर्मकर्तरि प्रयोगः। सिद्धान्तकौमुदी ग्रन्थं भवान् पश्यतु, वैयाकरणश्रेष्ठः वैयाकरणमणिः इति भवान् प्रसिद्धः अस्ति। कौमुद्यां यदि श्रमः नास्ति तर्हि भाष्ये श्रमः वृथा इत्यस्ति। कौमुद्यां यदि श्रमः अस्ति तर्हि भाष्ये श्रमः वृथा। कौमुदी यदि कंठस्था वृथा भाष्ये परिश्रमः, कौमुदी यद्यकंठस्था वृथा भाष्ये परिश्रमः। कौमुदी कंठे एव अस्ति चेत् भाष्ये श्रम एव नास्ति, लीलया ज्ञानं भवति इत्यर्थः। कौमुदी यदि अकण्ठस्था, कौमुदी यदि कंठे नास्ति तर्हि भाष्ये कियान् वा श्रमः क्रियतां, श्रमः व्यर्थः, वृथा भाष्ये परिश्रमः। सिद्धान्तकौमुदीकारः उक्तवान् कर्मकर्तरि प्रयोगः संभवति काष्ठं भिद्यते। यत्र कर्मभूतः अर्थः विना श्रमम् एव कर्तृवत् अनुभूयते, कर्म रूपी अर्थः यत्र कर्तृवत् अनुभूयते तत्र कर्मकर्तरि प्रयोगः संभवति। किञ्चित् काष्ठमस्ति, तत् काष्ठस्य तत्र परशोः किञ्चित् स्पर्शः एवं क्रियते स्वयमेव भिद्यते एव भाति। महान् श्रमः नावश्यकः। यदि काष्ठम् अत्यन्तं कठिनमस्ति तर्हि महता श्रमेण एवमेवं करणीयम्। एवं किञ्चित् एवम् आगच्छति चेदेव स्फुटितं भवति काष्ठं, तदा काष्ठं भिनत्ति इति वक्तव्ये काष्ठं भिद्यते इति प्रयोगः। तस्य कर्मकर्तरि प्रयोगः इति काष्ठमेव स्वयमेव आत्मानं स्फुटयति।
तादृशः वा अत्र रसः स्वाद्यते। रस एव स्वयम् आस्वादपदवीम् आगच्छति इति वा स्वीकरोतु। कर्मकर्तरि वा प्रयोगः, काल्पनिकभेदः राहोशिरः इत्यादिवत् स्तुतः आस्वादः न आस्वाद्यते, काव्यम् आस्वाद्यते। तो हि आस्वादः यत्र अस्ति तत्र ज्ञाता ज्ञानं ज्ञेयं कर्ता करणं कर्म त्रिपुटी न भवति। आस्वादः आस्वादकः आस्वाद्यम् इति अंशत्रयं न भवति, तापि काल्पनिकभेदः क्रियते। यथा मोक्षं प्राप्नोति इत्युच्यते, मोक्षः प्राप्तिपदार्थः न भवति, प्राप्यः नास्ति मोक्षः, स्वतः सिद्धः, प्राप्यपदार्थः नास्ति, सर्वत्र सिद्धः अस्ति। अस्माकं स्वरूपं यदस्ति तदपि स्वयं मुक्तमेव अस्ति। स्वयं मुक्तमेव तत्, किन्तु भ्रमात् अहं बद्धः इति स्वीक्रियते। अज्ञाननाशे सति पुनः मोक्षप्राप्तिः इति पृथक् प्रक्रिया नास्ति। यथा स्वप्ने कश्चन स्वप्नमेवं पश्यन्नस्ति, अरण्ये कुत्रचित् मार्गभ्रष्टः अहं कथं गृहं गच्छामि, महान्तं श्रमं कुर्वाणः अस्ति, दुःखं करोति, रोदनं करोति। प्रातःकाले जागरणं जातं, दृष्ट्वा अरे गृहे एव अस्मि। प्रातःकाले यदा गृहे एव अस्मि इति ज्ञातं तदा गृहस्य प्राप्तिः इति मम पृथक् नास्ति, गृहे एव अस्मि। तथापि भ्रान्त्यवस्थायां गृहप्राप्तिः इति पृथक् आसीत्। एवमेव मोक्षप्राप्तिः इति भ्रमः, तत्र त्रिपुटी न भवति। यत्र त्रिपुटी अस्ति तत्र भेदः भवति, भेदेनैव संसारव्यवहारः भवति। काल्पनिकभेदम् अङ्गीकृत्यापि रसः आस्वाद्यते, मोक्षः लभ्यते इत्यादि। अथवा कर्मकर्तरि प्रयोगः यथा काष्ठं भिद्यते, तत्र काष्ठं भिद्यते इत्यत्र काष्ठमेव कर्म काष्ठमेव कर्तृ, उभयथा विवक्षां कृत्वा एव काष्ठं भिद्यते इति प्रयोगः। तदुक्तम् अत्रापि तथैव भवति। आनन्दः मोक्षे आनन्दः एव तिष्ठति, आनन्दभोक्ता न तिष्ठति। यदि आनन्दभोक्ता इति वक्तव्यं तर्हि सः आनन्द एव भवति। आनन्द एव आनन्दं भुनक्ति, आत्मा एव आत्मानम् अनुभवति। तथा भवति। तदुक्तं रस्यमानतामात्रसारत्वात् प्रकाशशरीरात् अनन्य एव हि रसः। केन उक्तं न ज्ञायते। प्रकाशशरीरात् अनन्य एव हि रसः। प्रकाशशरीरं नाम अस्माकं ज्ञानमयं स्वरूपं। प्रकाशः नाम ज्ञानम्। अहम् अहम् इति यत् स्फुरणमस्ति एतद् ज्ञानमयम् अस्ति। तत् ज्ञानमयमस्ति इति कारणादेव सर्वमिदं ज्ञातं भवति। तद्यदि ज्ञानमयं नास्ति तर्हि पुरस्तात् स्थिताः पदार्थाः अपि अवश्यं न ज्ञायन्ते। स्वयं ज्ञानमयम्।
अत एव उत्पीठिकाया तृतीया एषा उत्पीठिका पुरस्तात् कः अस्ति न जानाति। ज्ञानस्वरूपमस्य नास्ति। अहं वृत्तेः ज्ञानस्वरूपमस्ति। अस्माकं शिरः न जानाति किमपि, केशः न जानाति किमपि। तत् प्रकाशशरीरम्। अस्माकम् आत्मस्वरूपं प्रकाशशरीरं। प्रकाशः ज्ञानार्थे प्रयुज्यते, केवलं किरणः इत्यर्थे नास्ति। प्रकाशशरीरम्। प्रकाशशरीरात् अनन्यः रसः, अभिन्नः एव रसः। सत्यं। यतोहि यदा रसः अनुभूयते सः रसः प्रमाणान्तरेण दर्शितो न भवति। कस्यचित् गानश्रवणं जातं, गानं शृण्वन् अस्ति, आनन्दः जायमानः अस्ति अन्तः। तदा अन्यः कोऽपि आगत्य आनन्दः तव हृदये जायमानः अस्ति, पश्यतु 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 इति न ज्ञापयति। ज्ञापनस्य नास्ति आवश्यकता। स्वयमेव द्योतितो भवति। प्रमाणान्तर निरपेक्षः रसः। यथा सूर्यः कुत्र अस्ति अन्विष्यामि इति टार्च् स्वीकृत्य कश्चन प्रातःकाले स्वयं द्योतितो भवति। एवम् अस्माकम् अहं वृत्तिः, अहं वृत्तिरपि अहम् अहम् इति स्फुरणमपि तथैव। अत एव अस्माकम् अहम् इदानीम् अस्मि वा, प्रायः न स्याम् इति कोऽपि न चिन्तयति। अहमस्मि इत्याकारकं ज्ञानं प्रमाणान्तरगम्यं न भवति। प्रत्यक्षम्, अनुमानं, शब्दः, उपमानं, यानि कानि वा प्रमाणानि सन्ति। पञ्चप्रमाणानि इत्युक्तवन्तः प्राभाकराः। अनुपलब्धिरपि प्रमाणमिति कथयन्तः भाट्टाः। माध्वाः अष्टौ प्रमाणानि। यथा कथञ्चित् प्रमाणं स्वीकुर्वन्तु, चार्वाकाः प्रत्यक्षमेव प्रमाणम्। बौद्धाः उक्तवन्तः प्रत्यक्षम् अनुमानमिति प्रमाणत्वेन। सांख्याः उक्तवन्तः प्रत्यक्षम् अनुमानं शब्दः। त्रीण्येव प्रमाणानि। नैयायिकाः उक्तवन्तः चत्वारि प्रमाणानि। तानि यानि कानि वा प्रमाणानि सन्तु, तैः प्रमाणैः अन्तरनुभवः न प्रमाणीक्रियते। तदेव प्रकाशशरीरात् अनन्य एव रसः। प्रकाशज्ञानमय आत्मस्वरूपमेदस्ति, ततः अभिन्न एव भवति, अन्यथा स्वयं वेद्यः न भवति। परेण ज्ञापनीयं तत् भवति। मम मुखे यत्र किमपि अस्ति चेत् मया एव न ज्ञायते। तदा दर्पणः आवश्यको भवति, अथवा अन्यः तत् कथयेत् तव मुखे इत्थमस्ति। एवं मम सुखं जातं वा न वा इति प्रमाणजिज्ञासा न भवति। एवम् अन्यत्रापि एवंविधस्थलेषु उपचारेण प्रयोगो ज्ञेयः। उपचारेण प्रयोगः रसानुभवात् तथैव। यदा त्रिपुटीलयः भवति, प्रमाता प्रमाणं प्रमेयम् इति त्रिपुटीलयः भवति, तदा अहम् इति अस्तित्वस्य यत् स्फुरणमस्ति, तत् स्फुरणम् एव आनन्दः इति भवति।
त्रिपुटी यदा भवति आनन्दः आच्छन्नो भवति। त्रिपुटी लयः यदा स्वयं भवति तदा अहम् इति प्रत्ययः एव आनन्दः इति अस्माभिः स्वीक्रियते। तस्मात् तत्र आनन्दात् भिन्नः अनुभोक्ता इति कोऽपि नास्ति। यथा अस्माभिः रोटिका भक्षका इति द्वौ पृथक्, तथा तत्र न भवति। एवम् अन्यत्रापि औपचारिकप्रयोगः द्रष्टव्यः। अन्यत्र स्थलेपि इत्थं प्रयोगः स्यात् अस्माकं ग्रन्थे। औपचारिकप्रयोगः इति मन्तव्यं। रसम् आस्वादयन्ति, रसः लभ्यते इत्यादि प्रयोगः स्यात् अग्रेपि वाक्येषु। तत्र इत्थमेव मन्तव्यं। काल्पनिकभेदमङ्गीकृत्य उच्यते। तदा कश्चन उत्थाय पृच्छति, ननु एतावता रसस्य अज्ञेयत्वमुक्तं भवति। कथं भो? सत्यम्, अज्ञेयत्वमुक्तं भवति। व्यञ्जनायाश्च ज्ञानविशेषत्वात् द्वयोः ऐक्यमापतितम्। सत्यम्। रसः रसानुभवात् पूर्वं ज्ञेयः। ज्ञानं ज्ञेयं ज्ञाता। इति त्रिपुटी। पुटः नाम पृष्ठम्। एवं एकं पृष्ठम्, एवं एकं पृष्ठम्, एवं एकं पृष्ठम्। एवं लौकिका सर्वेप्यनुभवाः त्रिपुटीमया। त्रयाणां पुटानां समूहः त्रिपुटी। यथा भवद्भिः दृष्टमस्ति पञ्चवटी इत्यादि शब्दः। पञ्चानां वटानां समाहारः, समूहः पंचवटी, त्रिपुटी। सर्वोऽप्यनुभवः लोके त्रिपुटीमयः। रसः यदा नानुभूयते तदा तस्य फीलिंग प्राप्तव्यमस्ति, तत् संवेदनीयमस्ति, संवेद्यम्, अत एव ज्ञेयम्। अनुभवात् पूर्वं तद् ज्ञेयम्। यदा त्रिपुटी लयः भवति तदा ज्ञानं ज्ञाता ज्ञेयमिति अंशत्रयं न तिष्ठति इति कारणात् रसस्य अज्ञेयत्वम् उक्तं भवति। रसः ज्ञेयः इति तु न भवति। त्रिपुटी लये प्राप्ते सति रसः ज्ञेयः इति न भवति। यथा मया उक्तं पूर्वोक्तं दृष्टान्तमेव स्मरन्तु। स्वप्नकाले गृहं प्राप्यमिति आसीत्, किन्तु यदा अहं गृहे एव अस्मीति ज्ञायते जाग्रदवस्थायां तदा गृहं प्राप्यमिति कथं भवति? रसानुभवकाले रसः ज्ञेयः इति तु न भवति। रसस्य ओरिजिनल रूपं यदा तदा न ज्ञेयः रसः। कथम्? अहम् इति यः पदार्थः स एव रसः। बहु सम्यक् अस्ति एतत्। किन्तु व्यञ्जनायाश्च ज्ञान विशेषत्वात् द्वयोः ऐक्यमापतितम्। किन्तु व्यञ्जनाया वृत्तिः अस्ति, व्यञ्जनावृत्तिः ज्ञानमयी वृत्तिः। यतो हि बुद्धिवृत्तिः भवति व्यञ्जनावृत्तिः। व्यञ्जना
यत्किञ्चित् ज्ञानरूपिणी अस्ति, रसः अज्ञेयः, व्यञ्जनया रसः ज्ञेयः इति लोके प्रयोगः भवति, किन्तु रसः स्वस्वरूपे अयम् अज्ञेयः त्रिपुट्याः अभावात्। किन्तु रसाभिव्यञ्जकत्वेन आलङ्कारिकैः या व्यञ्जनावृत्तिः अङ्गीकृता अस्ति, रसः अभिव्यङ्ग्यः इत्युच्यते आलङ्कारिकैः। व्यञ्जनया लभ्यः अस्ति रसः इति सिद्धान्तः अस्ति। व्यञ्जना बुद्धिवृत्तिः, तर्हि व्यञ्जनायाः यत्किञ्चित् ज्ञानरूपत्वं सिद्ध्यति, रसस्य तु अज्ञेयत्वं। व्यञ्जना यदि ज्ञानरूपिणी तर्हि व्यञ्जनया लभ्यः रसः यः अस्ति सः ज्ञेयरूपी एव अस्तु, द्वयोः ऐक्यमापतितम्। दृष्टान्तं स्वीकुर्वन्तु। स्वप्ने गृहं प्राप्य, जागृतावस्थायां गृहे एव आसीत्, न प्राप्यं तदा। एवं रसानुभवकाले रसः न ज्ञेयः। रसास्वादः कथं सिद्ध्यति इति प्रश्ने सति व्यञ्जनया सिद्ध्यति इत्युत्तरं प्रदत्तवन्तः वृद्धपण्डिताः। इदानीं किं जातमस्ति, व्यञ्जनायाः यत्किञ्चित् ज्ञानरूपत्वं भवति, अभिधापि तथैव। अस्माकं बुद्धौ यत्किञ्चित् स्फुरति चेत् तत् ज्ञानानुविद्धमेव भवति, अननुविद्धं किमपि न स्फुरति। ज्ञान किमुच्यते, ज्ञानेन आक्रान्तमेव भवति। व्यञ्जनापि तथैव। व्यञ्जनावृत्ति गतोस्तमर्कः सन्ध्यावन्दनं कुरु, ज्ञानमयत्वादेव अन्यं ज्ञानं स्फोरयति व्यञ्जनावृत्तिः। तर्हि व्यञ्जनावृत्त्या सिद्ध्यन् रसः अपि ज्ञानमयः स्यात्। रसस्यापि ज्ञेयत्वमापतितम्। कश्चन महान् तार्किकः स्यात्, तस्मादेवं प्रश्नं पृष्टः। अतएव उक्तमस्ति, स्वज्ञानेन अन्यथी हेतुः सिद्धेऽर्थे व्यञ्जको मतः, यथा दीपोऽन्यथा भावे को विशेषोऽस्य कारकात्। व्यञ्जकः व्यञ्जनावृत्तिः रसस्य अभिव्यञ्जिका इति आलङ्कारिकाः उक्तवन्तः। अभिव्यञ्जकत्वं कथं सिद्ध्यति इति चेत् अस्माकं सम्प्रदाये काचित् कारिका अस्ति। अभिव्यञ्जकस्य किं लक्षणम्, अभिव्यञ्जकपदार्थः कथं भवति, लक्षणश्लोकः अस्ति। स्वज्ञानेन अन्यथी हेतुः सिद्धेऽर्थे व्यञ्जको मतः, यथा दीपः। स्वज्ञानेन अन्य बुद्धि हेतुः, अन्य ज्ञान हेतुः व्यञ्जकः इत्युच्यते, यथा दीपः। यथा दीपः स्वयम् आत्मानं प्रकाशयन् पुरस्तात् स्थितं पदार्थान्तरमपि प्रकाशयति, तदा घटः पदार्थस्य अभिव्यञ्जकः इति उच्यते। दीपः स्वयमात्मानं प्रकाशयति, दीपज्योतिः। पुनः दीपः स्वयमात्मानं प्रकाशयन् पुरस्तात् स्थितम् अन्यं पदार्थमपि दर्शयति, तदा घटः न दीपः घटाभिव्यञ्जकः।
इति भवति। स्वयं प्रकाशमय पदार्थ एव अन्यं पदार्थं प्रकाशयितुम् अर्हति। अप्रकाशमयः पदार्थः अन्यं प्रकाशयितुं नार्हति। यथा उत्पीठिका आसन्दं न प्रकाशयति, न दर्शयति। तस्मात् उत्पीठिका आसन्दस्य अभिव्यञ्जिका इति वक्तुं न शक्यः। स्वज्ञानेन अन्यथी हेतुः सिद्धेऽर्थे व्यञ्जको मतः। सिद्धे अर्थे, अर्थः सिद्धः, अर्थः नाम वस्तु पदार्थः, सः सिद्धः भवेत्। सिद्धं पदार्थं दीपः अभिव्यञ्जयति। प्रकोष्ठे ऑलरेडी अस्माभिः आसनानि स्थापितानि सन्ति चेत् दीपमानयामश्चेत् सः दीपः तानि अभिव्यञ्जयति। सिद्धमर्थम् अभिव्यञ्जयति, असिद्धम् अर्थं न। सिद्धस्य अर्थस्य प्रकाशकः एव व्यञ्जकः इत्यर्थः। स्वज्ञानेन स्वप्रकाशेन एव अन्यथी हेतुः, अन्यज्ञानहेतुः व्यञ्जकः इत्युच्यते। सिद्धे अर्थे, अर्थे सिद्धे सति विषयः पदार्थः यदा सिद्धः अस्ति तदा स्वप्रकाशबलादेव तं सिद्धं पदार्थं प्रकाशयति, तदा व्यञ्जकः। यथा दीपः इत्युदाहरति। अन्यथा भावे को विशेषोऽस्य कारकात्। यदि अन्यथा भावः, अन्यथा स्थितिः अस्ति, एवं यदि नास्ति भवतामत्र, एवं यदि नास्ति तर्हि कार्यकारणभावात् अन्यत् किमस्ति तत्र? व्यङ्ग्यव्यञ्जकभावः नास्ति इत्यर्थः। यथा केचन पदार्थाः भवन्ति, पदार्थानाम् अभिव्यञ्जनं करोति दीपः। स्वयम् आत्मानं प्रकाशयन् अभिव्यञ्जयति। अयं सिद्धपदार्थः प्रकोष्ठे। तदा घटं प्रति प्रदीपः अभिव्यञ्जकः, व्यञ्जकः इति सिद्ध्यति। एवमेव रसः यदि ऑलरेडी सिद्धः, रसः यदि सिद्धः तर्हि व्यञ्जनावृत्तिः तं प्रकाशयति। भवतां मते प्रथमं रसः न सिद्धः। अलङ्कारशास्त्रे तथैव अस्ति। रसः प्रथमं सिद्धः नास्ति। पूर्वं स्थायी भावः, युज्यमानावस्थायां रसः। तर्हि व्यञ्जना व्यञ्जनया अभिव्यज्यते इति न वक्तव्यम्। घटे दीपेन घटो व्यज्यते इति तु सम्भवति। घटः सिद्धः अस्ति, किन्तु काव्यानुभवकाले स्थायी भावः जागृतिं न प्राप्तवान् अस्ति पूर्वम्। अप्राप्तावस्थाकाले रसः नास्ति। अप्राप्त असन्तं रसं व्यञ्जन प्रकाशयति इति वक्तव्यम्। तस्मात् किं कुर्वन्तु, काव्यस्य कार्यरूपेण, काव्यपदार्थः यः अस्ति कवेः तस्य कार्यं, यथा मेघस्य वृष्टिः कार्यं, तथा रसः कार्यरूपेण स्वीक्रियता। कारकं नाम अत्र कार्यकारणभावः इत्यर्थः। कार्यकाय
कारकात् विशेषः पार्थक्यं भेदः कः अस्ति? कार्यकारणभावात् भेदः कः अस्ति? काव्यस्य कार्यं रसः। काव्यात् अभिव्यङ्ग्यः रसः इति न वक्तव्यम्। रसः पूर्वं सिद्धः नास्ति। सिद्धे अर्थे व्यञ्जकः, असिद्धे अर्थे न व्यञ्जकः, असिद्धे अर्थे कारकः। वृष्टिः पूर्वं न सिद्धा, मेघः वृष्टिं जनयति। वृष्टिः कुत्रचिदस्ति, तां वृष्टिम् आनीय न प्रददाति मेघः। मेघः स्वयं वृष्टिं जनयति। दीपः तथा न करोति। घटं कुतश्चित् आनीय न प्रदर्शयति, आनीय स्थापितं घटं प्रदर्शयति। इति भेदः अस्ति। तस्मात् काव्यरसयोर्मध्ये व्यङ्ग्यव्यञ्जकभावः साहित्यशास्त्रे यः स्वीकृतः अस्ति सः साधीयान् न भवति। तत्र कार्यकारणभावः अङ्गीकरणीयः। मेघेन यथा वृष्टिः कार्यरूपेण जन्यते तद्वत् काव्येन रसः कार्यरूपेण जन्यते इत्यङ्गीकरणीयं भवति। सम्यक् पृष्टवान्। वयं शृण्वन्तः मूर्खाः यत्किञ्चित् अस्माकं पुरस्तात् प्रतिपाद्यते चेत् रसः व्यङ्ग्यः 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 इति केनचित् उक्तं कश्मीरयुवकेन आनन्दवर्धनेन, तत् परिपक्वबुद्धिः अपि नासीत्। तारुण्यकाले ग्रन्थः कर्तव्यः इति ग्रन्थकरणकण्डूतिः उत्पद्यते, प्रशस्तिः प्राप्तव्या इत्यादि भिन्ना बुद्धयः उत्पद्यते। तदर्थं कञ्चन ग्रन्थं कृतवान् ध्वन्यालोकः। तद् ग्रन्थं स्वीकृत्य एतैः नाट्यमेव नरी नृत्यते। अभिव्यङ्ग्यः रसः कथं भवति तत्? इत्युक्तदिशा घटप्रदीपवत् व्यङ्ग्यव्यञ्जकयोः पार्थक्यमेवेति कथं रसस्य व्यङ्ग्यता इति चेत् सत्यमुक्तम्। दर्पणकारः भीतः भूत्वा तस्य सिद्धान्तं स्वीकृतः। सत्यमुक्तं रसः न अभिव्यङ्ग्यः। घटप्रदीपवत् व्यङ्ग्यव्यञ्जकयोः पार्थक्यम्। व्यञ्जनापि ज्ञानमयी चेत् रसः अपि ज्ञानमयः स्यात्। तत्तु नाङ्गीकृतं तेन। त्रिपुट्यभावे सति ज्ञानं ज्ञेयं ज्ञाता इति पृथक् न भवति। किन्तु व्यञ्जनया रसः अभिव्यज्यते इति सिद्धान्तः स्वीक्रियते चेत् व्यञ्जनया ज्ञानमयत्वात् रसस्य ज्ञेयत्वम् अङ्गीकरणीयं भवति। तदा किं भवति? व्यञ्जनरसयोः ऐक्यमापते। किन्तु यत्र लोके व्यङ्ग्यव्यञ्जकभावः दृष्टः तत्र व्यञ्जकः अन्यः व्यङ्ग्यः अन्यः। यथा प्रदीपः घटः, ऐक्यं वक्तुं न शक्यं। पार्थक्यमेव इति कथं रसस्य व्यङ्ग्यता इति पूर्वपक्षी पृष्टवान्। इदानीं रसस्य व्यङ्ग्यता कथं? यदि व्यङ्ग्यपदार्थः इति उच्यते तर्हि पूर्वं सिद्धः स्यात्, घटवत्। सिद्धः नास्ति तर्हि वृष्ट्यादिवत् स्वीक्रियताम्। यदि वृष्ट्यादिवत् स्वीक्रियते तर्हि कार्यकारणभावः अङ्गीकरणीयः, व्यङ्ग्यव्यञ्जकभावः न। दर्पणकाराः किञ्चित् जलं पीतवन्तः। अरे अयं प्रश्नः दृढीयान् अस्ति भो। सत्यमुक्तं भवता सत्यमुक्तम्। अहं चिन्तयामि प्रायः अयं भीतः स्यात्।
अलङ्कारिकाणां सिद्धान्तः रसः व्यङ्ग्यः इति। रसः व्यङ्ग्यः इति वक्तुं न शक्यं, यतोहि तत्र घटप्रदीपवत् परस्परस्थितिः न दृश्यते। घटप्रदीपवत् यदि स्थितिः न दृश्यते तर्हि मेघवृष्टिवत् इति स्वीकरणीयं। काव्येन रसः जन्यते इति वक्तव्यं। तदा कार्यकारणभावः व्यञ्जन रसयोर्मध्ये अथवा काव्य रसयोर्मध्ये कार्यकारणभावः अङ्गीकरणीयः, न तु व्यङ्ग्यव्यञ्जकभावः इति चेत् सत्यम्। अत एव आहुः विलक्षण एवायं कृतिज्ञप्तिभेदेभ्यः स्वादनाख्यः कश्चित् व्यापारः। अत एव रसन आस्वादन चमत्करणादयो विलक्षणा एव व्यपदेशाः इति। अभिधा विलक्षण व्यापार मात्र प्रसाधन ग्रहिलैः अस्माभिः रसादीनां व्यङ्ग्यत्वमुक्तं भवति। सत्यम्। अलङ्कारशास्त्रस्य मार्मिकः अर्थः एव दर्पणकारेण उक्तः। रसः अभिव्यङ्ग्यः नाम रसः व्यङ्ग्यः। रसः न वाच्यः न लक्ष्यः। रसः न वाच्यः। कुतः न वाच्यः? संकेताभावात्। कस्यचित् श्लोकस्य रसे संकेतः नास्ति। शून्यं वासगृहं विलोक्य शयनादुत्थाय किञ्चिच्छनै इत्यादि श्लोकस्य शृङ्गारे संकेतः अस्ति इति नास्ति। तस्मात् न वाच्यः रसः। तर्हि लक्ष्यः अस्तु इति चेत् मुख्यार्थबाधादिकारणाभावात् न रसः लक्ष्यः। किन्तु प्रतीयमानस्य काचित् गतिः कल्पनीया। तदर्थं व्यङ्ग्यः इति स्वीकरोतु। किन्तु व्यङ्ग्यव्यञ्जकभावः यदि स्वीक्रियते तर्हि घटप्रदीपवत् पृथक् पृथक् सिद्धस्थितिः आवश्यकी। तथा तु नास्ति। काव्यं यदा श्रूयते तस्य श्रवणे सम्यक् जाते सति एव रसानुभवः भवति। तर्हि मेघः यदा सम्यक् भवति तदा वृष्टिः न सिद्ध्यति। किञ्चित् कालगमनानन्तरमेव वृष्टिः दृश्यते। उत्तरकालकार्यरूपेण स्पष्टतया दृश्यते वृष्टिः। कार्यं तत् रसः अपि तथैव। तर्हि कार्यरूपेणापि अलङ्कारिकैः रसः न स्वीक्रियते। तत् कथं न कार्यमिति अग्रे प्रदर्शयति। रसः न कार्यं, काव्यस्य कार्यं न रसः। विलक्षण एव अयं कृतिज्ञप्तिभेदेभ्यः स्वादनाख्यः कश्चित् व्यापारः। अत्र स्वादनाख्यः कश्चन व्यापारः अस्ति। अभिधाव्यापारः नास्ति, कार्यकारणव्यापारः नास्ति, ज्ञापनव्यापारः। अभिधा लक्षण व्यञ्जन इत्यादयः ज्ञापनव्यापारः। अर्थज्ञापनपराः खलु सर्वे। ज्ञप्तिः ज्ञापनव्यापारेभ्यः अपि अत्यन्तं विलक्षणः विभिन्न एव अयं आस्वादनाख्यः व्यापारः। इममेव व्यापारं भट्टनायकः भोगीकरणव्यापारः भोगकृत्वव्यापारः इति उक्तवान्। भोगीकरणव्यापारः आनन्दः न ज्ञाप्यः खलु। आनन्दः न ज्ञाप्यः। कृतिः कार्यकारणभावः, ज्ञप्तिः ज्ञापनम्। कार्यकारणभावादि नाना कारणात्
रसः न भवति। स्वादनाख्यौ व्यापारः, स्वादनाख्यौ व्यापारः सहृदय हृदयधर्मरूपेण अस्ति, सहृदयस्य अन्तःकरणे अस्ति, तेन रसः अनुभूयते। रसः न वस्तुतः, रसः न अभिधया, न लक्षणया, न व्यञ्जनया, न कार्यकारणभावेन, अपि तु स्वादनाख्यव्यापारेण सहृदय अन्तःकरणस्थितेन। अतएव रसना आस्वादना चमत्करणादयो विलक्षणाः एव व्यपदेशाः अस्माभिः। अतएव उक्तम् रसः लक्ष्यः वाच्यः इत्यादि रूपेण न उक्तम्। रसना इति व्यावपारेण आस्वाद्यते रसः इत्युक्तम्। आस्वादनव्यावपारेण आस्वाद्यते रसः। प्राचीनपण्डिताः अपि तथैव उक्तवन्तः। चमत्करण व्यापारेण प्राप्यते रसः इत्यपि उक्तवन्तः। लोचनकारादयः विलक्षणानि एव नामकरणानि अस्ति, व्यपदेशाः सन्ति, विभिन्नाः एव। किन्तु वयं तु अभिधादिविलक्षणव्यापारमात्रप्रसादनग्रहिलैः रसः यः अस्ति अयम् अभिधयापि न प्राप्यते, लक्षणयापि न प्राप्यते इत्यत्र अस्माकं प्रधानतया प्रतिपादनं कर्तव्यमासीत्। यतोहि प्राक्तनाः सर्वे तथा उक्तवन्तः, नैयायिकादयः अपि तथैव मन्यन्ते। तत्तु न इति प्रतिपादनपरैः अस्माभिः इति साधनं तत्र ग्रहिलैः आग्रहवद्भिः अस्माभिः रसादीनां व्यङ्ग्यत्वं। रसाः न व्यङ्ग्याः, आस्वादरूपाः। विलक्षणव्यापारेण गम्यः, अभिधादिभिस्तु न प्राप्यः अयम् इति प्रतिपादने ग्रहिलैः अत्यन्तम् आग्रहयुक्तैः अस्माभिः रसः व्यङ्ग्यः, न वाच्यः न लक्ष्यः, व्यङ्ग्यः इति उक्तः।